EPG संस्कृतपाठशालायां भवतां हार्दिकं स्वागतम्। अहमस्मि डॉक्टर रामसलाही द्विवेदी। अहं श्री लाल बहादुर राष्ट्रीय संस्कृत विद्यापीठे व्याकरण विभागे अध्यापनं करोमि। अत्र भवतां समक्षं हलन्त पुल्लिङ्गस्थ शब्दानां विवेचनोपक्रमे जकारान्तात् आरभ्य दान्तं यावत् शब्दानां विवेचनं करिष्यामः। तत्र इदं सुप्रसिद्धं यत् अक्षरसमाम्नायानुरोधेन यथा हल प्रत्याहारः सम्भवति तथैव हल प्रत्याहारान्तर्गते प्रकरणमिदं स्थापितमाचार्येण। अत्र जबगडदस इति सूत्रं सुप्रसिद्धम्। अस्मिन् सूत्रे येन क्रमेण आदौ जकारः, पश्चात् वकारः, गकारः एवं क्रमेण यावन्तोऽपि वर्णाः समापतन्ति तेषामेव क्रमम् आधारीकृत्य अत्र विवेचनम् उपस्थाप्यते। अत्र पाठे केचन विधयः एवं विधाः अपि भविष्यन्ति। येषां विधीनां निपातनम् इष्यते। निपातनमिति शब्दस्य व्याकरणशास्त्रे अयमर्थः यः विधिः केनापि सूत्रेण ज्ञापकेन वा न सम्भवति तं विधिं सम्पादयितुं कञ्चित् आन्पूर्वीमन्तं शब्दमुपदिश्य तस्य शब्दस्य सिद्ध्यर्थं यावन्तोऽपि विधयः अपेक्षिताः सन्ति तेषां समेषां विधीनां परिकल्पनमेव निपातनं जायते। इदञ्च निपातनं क्वचित् अपूर्वं साधयति, क्वचित् प्राप्तमपि बाधयति। अतः अत्र निपातनं बाधकं भवति, सर्वतो बलवद् भवति इत्यस्यापि सिद्धान्तस्य ज्ञानं कर्तव्यमेव। तत्रादौ ऋत्विक् शब्दः भवति। अयञ्च शब्दः ऋतुपूर्वपदात् यज धातोः कुन् प्रत्यये सिद्ध्यति। कुन् प्रत्ययस्य नकारे इस संज्ञा प्रवर्तते, तेन लोपः। ककारस्यापि संज्ञा जायते। लसक् तद्धिते अयं प्रत्ययः तद्धित् भिन्नः प्रत्ययः। अतः तत्प्रत्यस्थः आदिककारः इस्संज्ञको भवति। इकारस्य च उपदेशे जन्नासिक इत्यनेन इस्संज्ञा जायते। समेषाम् इत्संज्ञकवर्णानां तस्य लोपः इत्यनेन लोपः। अतएव अस्य अपरम् अविधेयं भवति सर्वापहारि लोपः इति। तत्र कुन् प्रत्यये सम्पन्ने तस् सर्वापहारि लोपे च कृते तस्य कित्वात् सम्प्रसारणं च जायते। यणि ऋत्विज शब्दः सम्पद्यते। अत्र जकारान्तः शब्दः अस्ति। तेन अस्य प्रात्पदिकसंज्ञायां कथमिति प्रात्पदिकसंज्ञा केन सूत्रेण प्रात्पदिकसंज्ञा यदा विचार्यते तदा कत्तद्धितसमासासित सूत्रम् उपस्थाप्यते। कत्संज्ञा विधायकं सूत्रमत्र उपस्थापितम् आचार्येण कृततिङ् इति। अस्य व्याख्यानम् अवश्यमेव ध्येयम्। आचार्येण वृत्तिः कृता सन्निहिते धात्वधिकारे इत्यादिना। अर्थात् धात्वधिकारे पठिताः ये प्रत्ययाः तिङ्भिन्नाः भवन्ति तेषां कृत् संज्ञा भवति। अत्र धातोः विहितमिति विशेषणं नोपात्तं। कथं कृत्वा तत् विचार्यते यत् वर्णात्कारः इति वार्तिकं वर्तते तत् कार् प्रत्ययस्य विधानं भवति। कार् प्रत्ययः वर्णाद् विधीयते तथा अकारः, इकारः, उकारः नेमे धातवः वर्तन्ते। यदि धातोः विहितस्यैव तिङ्भिन्नस्य प्रत्ययस्य कृत् संज्ञा स्यात् तदा अकारः, इकारः, उकारः इत्यत्र प्रातिपदिकत्वं न स्यात्। तत्फलं च विभक्तिदर्शनम् एव कल्पयितुम् इदानीं शक्यते। अतः सन्निहिते धात्वधिकारे तिङ्भिन्नाः प्रत्ययाः कृत्संज्ञकाः भवन्ति इत्यादिना आचार्येण व्याख्यातम्। पुनश्च यदा कुन् प्रत्ययः सकृत् प्रत्ययः जातः तत्फलमिदानीं प्रातिपदिकसंज्ञारूपेण स्पष्टतः प्रतिभाति। ततः सुविभक्तौ अनुबन्धलोपे हलङ्यादिलोपे ऋत्विज इति शब्दः जातः। यद्यपि प्रकारान्तरेणापि कुत्वं भवितुमर्हति तथापि विशेषविहितत्वात् कुन् प्रत्ययस्य कुः, कुन् प्रत्यान्तस्य कुत्वं भवति इत्यर्थकेन अत्र कुत्वं विधेयम्। जकारः तृतीयवर्णः तस्य स्थाने गकारः भवति। ऋत्विग्रूपं जायते। शर्तेन ऋत्विक् एवं कृत्वा ऋत्विक्, ऋत्विक्, ऋतुजौ, ऋतुजः इत्यादीनि रूपाणि भवन्ति। इदं प्रकरणं हलन्तपुल्लिङ्गप्रकरणम्। अतः भ्यामादौ कुत्वं जायते। सप्तम्याः बहुवचने तु कुत्वे सति सत्वं पुनश्च का ख संयोगेच्छा इत्यादिना ऋत्विक्षु इत्यादि रूपं जायते। संबोधने तु
यथा प्रथमायाः रूपाणि भवन्ति तानि एव रूपाणि परकल्पनीयानि भवन्ति। यद्यपि ऋत्विक् इति शब्दस्य विवेचनावसरे तदनन्तरं दध्रिक् इति शब्दः उपसतो भवति, तत्र धृस् धातुः समूर्धन्यसकारान्तः परन्तु तस्य विवेचनम् अग्रे करिष्यते। इदानीं तु जान्तशब्दानां विवेचनस्य अवसरः, अतः तदग्रे समुपात्तः शब्दः युजुशब्दः तस्य विवेचनम् इह उपस्थाप्यते। तत्र सज शब्दः इत्यपि भवति। अस्यापि कुन् प्रत्यये सर्वापहारी लोपे कुत्वादिना सृक् सृक् सजौ सजः सजं सजौ सजः इत्यादीनि रूपाणि भवन्ति। तथापि सृक् शब्दः पुल्लिङ्गे न प्राप्नोति, अस्य स्त्रीलिङ्गे विधानम्, अतः विशेषतया तस्य व्याख्यानं तत्रैव करिष्यते। अत्र युज धातुः उपात्तः, तत्र युज धातोः कश्चित् प्रक्रियाविशेषः सम्भवति, अतः सामान्यतः तस्य प्रक्रियाविशेषस्य निर्देशनमत्र क्रियते। अत्र सूत्रे केवलं युज धातोः पाठः, अतः तस्यैव युज धातोः नुमागमोऽपि भवति। तत्र सूत्रमस्ति युजेर समासे। अत्र समासरहितस्य युजुशब्दस्य सर्वनामस्थाने परतः नुम् स्यात् इति सूत्रार्थः। तेन सुयुज इत्यवस्थायां समासः वर्तते, अतः अत्र नुमागमो न भवति। हलङ्ग्यादिलोपे जकारस्य कुत्वे चरत्वादिना च सुयुक् सुयुक् इत्यादि रूपं सम्भवति, परन्तु यदा अयं शब्दः केवलः भवति तदा युज् धातोः नुम् कृते युञ्ज इति रूपं जायते। हलङ्ग्यादिलोपे संयुगादिलोपे नकारस्य कुत्वे युङ् युञ्जौ युञ्जः इत्यादीनि रूपाणि भवन्ति। नुम् विधानं केवलं सर्वनामस्थानेषु, अतः ससादौ नुमः विधानं नेष्टं, तेन युजः युजा युग्भ्यां युग्भिः इत्यादीनि रूपाणि तत्र भवन्ति। अत्र ध्येयं युजेर समास इत्यत्र इकारः निर्दिष्टः, अतः यत्र इकारः वर्तते तत्रैव नुमः अवसरः भवति। यत्र युज्यते इत्यादिना विग्रहः क्रियते तत्र इकारस्य अभावात् नुमः विधानं नेष्टम् इति आचार्याणाम् अभिप्रायविशेषः वर्तते। तेन युङ् इति रूपं न भवति, युज्यते इति युक् युक् इत्यादिना तस्य व्याख्यानं कर्तव्यं, परन्तु यदा युञ्जति इति विग्रहः तदा युङ् युङ् इत्यादिना तस्य व्याख्यानम् अवगन्तव्यम्। एवं प्रकारेण अत्र खन् खञ्जौ खञ्जः खजिवैकल्ये अत्रापि नुम् कृते खञ्ज इति शब्दः कुन् सर्वापहारी लोपे हलङ्ग्यादिलोपे संयुगान्तलोपे अत्र कुन् प्रत्ययस्य कुः इत्यनेन कुत्वं न भवति। कथमिति ऋत्विक् दध्रिक् इत्यादि सूत्रे खन् इत्यस्य पाठस्याभावात्, तेन खन् खञ्जौ खञ्जः इत्यादीनि रूपाणि अत्र भवन्ति। पुनश्च राज्यदीप्तौ इत्यस्य धातोः प्रकरणम् उपस्थाप्यते। अनेन क्विपि भ्रश्च भ्रज सृज मृज यदाज भ्राजच्छसांसः इत्यनेन सत्वे जस्त्वे चर्त्वे च राट् राट् राजौ राजः राजं राजौ राजः राड्भ्याम् इत्यादीनि रूपाणि प्रचलन्ति। हलादिषु पदसंज्ञायां सत्यां जस्त्वादिना एतानि रूपाणि सम्भवन्ति। सप्तम्याः बहुवचने धुटादीनामपि समागमः लाट्सु लाट्सु इत्यादि रूपद्वयम् अपि कर्तुं शक्यते। एवमेव भ्राज्य धातोः रूपाणि भवन्ति। भ्राट् भ्राट् भ्राजौ भ्राजः। पुनश्च देवपूर्वकात् यज धातोः कुप्रत्ययकते अनुबन्धलोपे संप्रसारणे पररूपे गुणे देवेज शब्दः, अस्यापि देवेट् देवेट् देवेजौ देवेजः इत्यादीनि रूपाणि भवन्ति। एवमेव विश्वषट् शब्दः भवति। यद्यपि ऋत्विक् दध्रिक् इत्यस्मिन् सूत्रे सृ धातोः पाठः वर्तते, तथापि भाष्यकृता रज्जुसृभ्याम् इति प्रयोगः कृतः। अतएव यत्र केवलः सृ धातुः तत्रैव तस्य सूत्रस्य प्रवृत्तिः, यत्र समासादिना प्रयुक्तः तत्र तस्य प्रवृत्तिः न भवति। अतएव भाष्यकारः उक्तं प्रयोगम् उपादाय निर्दिशति। भाष्यकारस्य प्रामाण्यमपि अस्माकम् आनुकूल्याय भवति। अत्र भ्राज्य धातुः सत्त्वविधौ उपात्तः। भ्रश्च भ्रज सृज मृज यजाज भ्राजच्छसांसः स च भ्राज्यदीप्तौ फणादिरेव गृहीते, तेन बिभ्राट् बिभ्राट् इति रूपं भवति। एज् भ्रेज् भ्राज्यदीप्तौ इत्यत्र पठितः भ्राज्य धातुः तस्य कुत्वमेव श्रूयते, अतः बिभ्राग् बिभ्राग् इत्यादि रूपं तस्य उपलभ्यते। फलादिषु सर्वत्र कुत्वं भवति, अजादिस्तु जकारश्रुतिः स्पष्टा एव जायते। एवमेव जान्तेषु परिव्राट् शब्दः
परपूर्वक भृधातोः कुविप्रत्यये परो विजये सह पदान्तिति वार्तिकेन जकारस्य सत्वम् उपधायाः दीर्घस्य विधीयते तेन परिव्राट् परिव्राट् परिव्राजौ परिव्राजः इत्यादीनि रूपाणि तस्य सामान्यतया भवन्ति। सप्तम्याः बहुवचने डहसि धुट् इत्यस्य प्रवृत्त्या चरत्वेन च तत् रूपद्वयम् उपलभ्यते तस्य प्रक्रियाविशेषः पूर्ववत् सोऽपि स्वयमेव कल्पनीयः। एवं कृत्वा विश्वशब्दः अपि यदा राजधातोः पूर्वस्मिन् भवति तदापि दीर्घः भवति। कथमिति चेत् विश्वस्य वसुराटोः अर्थात् विश्वपूर्वक राज्यधातोः कुप्रत्यये अनुबन्धलोपे विश्वस्य वसुराटोः इति दीर्घे जस्ते चर्ते च विश्वाराट् विश्वाराट् एवं प्रकारेण तस्य अनेकानि रूपाणि सम्भवन्ति। अत्र उपलक्षणविधिना दान्तस्यापि राट् शब्दस्य बोधः करणीयः। अजादौ जकारश्रुतिः हलादौ डकारश्रुतिः स्पष्टैव सप्तमी बहुवचने सामान्यतः यानि रूपाणि भवन्ति तेषामेव प्रकल्पना स्वयमेव अत्र कल्पनीया। अत्र भ्रस्य धातुः पश्यतो भवति। भ्रस्य पाके इत्यस्मात् निष्पन्नस्य भृट् शब्दस्य निरूपणं करणीयं भवति। तत्र प्रक्रियायाम् उपात्तं सूत्रमाचार्येण श्रीदीक्षितेन इस्कोः संयोगाद्योरन्ते च अत्र भ्रस्य पाके कुविप्रत्यये कृते सम्प्रसारणे च कृते पररूपे भृश्च इति भवति। सौ अनुबन्धलोपे तस्य हलङ्ग्यादिलोपे इस्कोः संयोगाद्योरन्ते च इत्यनेन संयोगाद्यस्य सकारस्य लोपे भृज जस्त्वादिना भृट् भृट् भृजौ भृजाः इत्यादीनि रूपाणि भवन्ति। अत्र इस्कोः संयोगाद्योरन्ते च इति सूत्रस्य विवेचना क्रियते। सश्च कश्च इति स्कौ तयोः स्कोः अत्र मुख्यं स्थाने स्कोः इति अर्थात् अनयोः स्थाने लोपः स्यात्। कथं भूतयोः स्कोः संयोगाद्योः अत्र संयोगः कीदृशः स्यात् तर्हि झलित्यनुवृत्तं भवति। पदान्ते स्कोः संयोगाद्योः पदान्ते च पदान्ते इति पदं सूत्रोपात्तमेव अर्थात् झलि परतः यः संयोगः तदाद्वयोः स्कोः लोपः स्यात् एवञ्च पदान्ते विद्यमानः यः संयोगः तदाद्वयोः स्कोः लोपः भवति इति प्रकारेण अर्थः अत्र अवगन्तव्यः। तत्र हलङ्ग्यादिना लोपे संयोगः पदान्ते विद्यमानः जातः अतः तदाद्वयवस्य सकारस्य लोपः। अत्र गृहीज्या वै वृधि वष्टि विचति भृश्यति पृच्छति भजतीनां गिति च इत्यनेन संसारम्। अत्र ऊर्ज शब्दः प्राप्यते। तत्र ऊर्ज बलप्राणनयोः अयं धातुः तौदादिकः तत्र कुपि नि लोपः अतो लोपः इत्यनेन अकारलोपः तेन जान्तः ऊर्ज शब्दः निष्पन्नः। हरादिषु सत्त्वविधेः प्राप्तेरभावात् कुत्वमेव विधीयते अजादिप्रत्यये जकारश्रुतिः स्पष्टैव भवति। एवं प्रकारेण दिङ्निर्देशविधिना जान्तशब्दानां विवेचनम् अस्माभिः साधितम्। एवमत्र ध्येयम् येषां शब्दानां विवेचनावसरे प्रक्रियाविशेषाः नोपलभ्यन्ते तेषां निदर्शनम् आचार्यस्य मुख्यं कर्म न भवति। अतः प्रक्रियाविशेषानुरोधेन इदानीं दान्तशब्दानां विवेचना उपस्थाप्यते। तत्र दान्तशब्दानां विवेचनावसरे एकं सूत्रं भवति तदो सह सावनन्तयोः। अत्र तदादीनामः इत्यनेन अवयवषष्ट्या तदादीनामः अनन्तयोः तदोः सह भवति सौपर्तः इत्यादि रूपेण तस्य व्याख्यानं कर्तव्यं भवति। अतः सौपर्तः तदादीनाम इत्यत्वे पररूपे च कृते अनन्तभूतस्य तदाद्वयवस्य तकारस्य स्थाने सकारः अतः स इति रूपं जायते। अत्र हलन्तात् परत्वाभावात् हलङ्गादिलोपो न प्रवर्तते। ऋत्वे विसर्गे च कृते सः तौ ते कथनस्य अयमभिप्रायः तदादीनामः इत्यनेन विभक्तिपरतः अत्वं विधीयते। अतः अत्र अत्वविधानेन यद्यपि हलन्तशब्दविधिः साक्षात् नोपपद्यते तथापि हलन्तशब्दस्यैव व्याख्यानमिति मत्वा ये विधयः हलन्तत्वेनुपात्ताः तेषां समेषां विधीनामत्र विवेचनमुपात्तं। तत्र तेषामिति प्रयोग विवेचनावसरे सूत्रमस्ति आम् सर्वनाम्नः सुट्। तत्र सर्वनाम्नो विहितस्य अतः परस्य इत्येव व्याख्यानं कृतम्। अतः तच्छब्दः यदा आसीत् तदा आमः विभक्तेः उत्पत्तिर्जाता। अतएव
पश्चात् तदादीनामः इत्यत्वे पररूपेऽपि सर्वनाम विहितत्वेन अतः परत्वेन सुटागमे कृते सति सर्वेषामित्यादिवत् अत्रापि तेषाम् इत्यादि रूपं परिकल्पनीयं भवति। तदादीनां संबोधनं नास्ति इत्युत्सर्गः। उत्सर्गः इति कथनस्य अभिप्रायः सामान्य विधिः, नियमः नास्ति। अतएव भाष्यकृता हे स इत्यादीनाम् उदाहरणमपि उपात्तं। तेन उत्सर्गः इति सामान्य विधिः अस्ति, न तु कश्चित् नियमः अस्ति। तेन आचार्येण तदादीनां संबोधनं नास्ति उत्सर्गः इति कृत्वा तस्य विवेचनम् उपात्तम्। यतोहि स्वीयं सर्वं नमयति इति सर्वनाम स्वातन्त्र्येण सर्वादिगण पठितः शब्दः यथा स्वकीयं साकल्येन अर्थम् उपस्थापयति, स्वातन्त्र्येन अर्थम् उपस्थापयति, तदेव तत् सर्वनामता भवति। संज्ञायाम् अर्थविशेषे रूढरूपत्वेन अभिधायाः नियमः जायते, संकोचः जायते। अतः साकल्येन अर्थस्य उपस्थित्यभावात् तत्र सर्वनामता भज्यते। विशेषणेऽपि अर्थान्तरे उपसंक्रान्तत्वेन स्वातन्त्र्येन अर्थोपस्थापकत्वाभावेन तत्र सर्वनामपदस्य यः अक्षरार्थः सानुगुण्यं नोपैति, अतः तस्य सर्वनामता न भवति इत्यपि परिकल्पनीयं भवति। एवं प्रकारेण यदा तमतिक्रान्तः अति तत् अत्र सत्त्वादीनां विधीनाम् अवसरः न प्राप्यते। अतएव अत्र तदादीनाम् इत्यस्य अनुवर्तनं जायते। तदा दान्तानि रूपाणि भवन्ति, उपसर्जनत्वात् तदादिविधेः अत्र प्रवर्तना न जायते। अतएव अतित्यद्, अतित्यदौ, अतित्यदः इत्यादीनि रूपाणि भवन्ति। अनवादेशविषये एनम्, एनौ, एनान्, एनेन, एनयोः इत्यादीनि रूपाणि सुप्रसिद्धानि एव। अन्वादेशविषयः अस्माभिर्पूर्वेषु पाठेषु बहुधा चर्चितः, अतः विस्तरभयात् अत्र अन्वादेशविषयता नुपस्थाप्यते। तत्तु युष्मत् शब्दस्य निरूपणावसरे प्रथमैकवचने त्वम् अहमिति रूपद्वयं जायते। युष्मत् शब्दात् त्वम्, अस्मत् शब्दात् अहमिति तत्र सूत्राणि भवन्ति। गे प्रथमयोरं मपर्यन्तस्य त्वाहौसौ शेषे लोपः अतो गुणे अमिपूर्वः इत्यादीनि। गे प्रथमयोरम् इत्यनेन गे इत्यस्य स्थाने अथवा गे इत्यनेन चतुर्थैकवचनम् अवगन्तव्यं। तच्च पदं लुप्तषष्ठीकम्, अन्यथा गेः इति स्यात्, परन्तु गेः इति कृतमस्ति, तेन लुप्तषष्ठीकं पदमिति बोद्धव्यमस्ति। प्रथमयोः इत्यनेन प्रथमा द्वितीययोः। आचार्यस्य शैली यद् प्रथमयोः इति यदा इत्यस्य उल्लेखं करोति तदा प्रथमा द्वितीययोः, यथा प्रथमयोः पुरुषवर्णः इत्यादिषु तत् प्रथमा द्वितीययोः इत्यादि अर्थः स्पष्टतः जायते। अतएव अत्रापि प्रथमयोः इपदेन प्रथमद्वितीययोः इत्यर्थः अवगन्तव्यः। तत्र अतएव द्विवचनं संगच्छते। अत्र सूत्रे युष्मदस्मद्भ्यां गसोवसित् इत्यतः युष्मदस्मद्भ्याम् इति सूत्रमपि अनुवर्तते। अर्थात् युष्मदस्मत् शब्दाभ्यां परस्य गे इत्यस्य प्रथमाद्वितीयोश्च इत्ययोः स्थाने अमादेशः भवति। अत्र मपर्यन्तस्य इति सूत्रम् अधिकारसूत्रं, तथा च त्वाहौसौ इत्यत्र मपर्यन्ताधिकारः जायते। तथा च युष्मदस्मदोः अनादेशे इत्यतः युष्मदस्मदोः इति अनुवर्तेते। एवञ्च मपर्यन्तेन सह वैयधिकरणेन अन्वयः, तेन युष्मदस्मदोः मपर्यन्तस्य त्वा अह इत्येतौ आदेशौ स्तः सौ परे इत्यर्थः जायते। पुनश्च शेषे लोपः इत्यस्य व्याख्यानं कथमाचार्यैः आत् यत् निमित्तेतरविभक्तौ परतः युष्मदस्मदोः अन्तस्य लोपः स्यात्। अयं भावः प्रकरणे यत् आत्वं विधीयते प्रथमायास्य द्विवचने भाषायां यत्त्वं विधीयते एवचित् इत्यनेन सूत्रेण युष्मदस्मदोः अनादेशे द्वितीयायाञ्च इत्यनेन आत्वं विधीयते। अतः उपर्युक्त सूत्र विषयता भिन्न विषयतायां विभक्तौ परतः युष्मदस्मदोः अन्तस्य लोपः स्यात्। अत्र केचन टी इत्यस्यापि लोपं साधयन्ति, तत्तु यथावसरं व्याख्यास्ये। एवञ्च युष्मत्सु अस्मत्सु इत्यवस्थायां सुद्वयस्यापि अमादेशे त्वाहौसौ इत्यनेन मपर्यन्तस्य त्वा अह इत्यादेशे अन्यस्य तकारलोपे शेषे लोपः इत्यनेन लोपे त्वा आ अम् अह आ अम् इत्यवस्थायां पूर्वयोः कार्योः अतो गुणे इत्यनेन पररूपे
अमासः अमिपूर्वः इत्यनेन पूर्वरूपे त्वम् अहम् इति रूपद्वयं जायते। ततो अग्रे एवं विचारितवान् ग्रन्थकारः यत् त्वं स्त्री अहं स्त्री इत्यत्र त्व अम् अह अम् इत्यवस्थायां स्त्रियः बोधात् अन्तरङ्गत्वात् टाप् कथं न प्रवर्तते। अस्य प्रश्नस्य समाधानं स्पष्टमेव अलिङ्गे युष्मदस्मदि, अर्थात् अत्र लिङ्गस्य अभावात् स्त्रीत्वं स्पष्टतरं न प्रतिभाति, तेन अत्र आत्वं न भवति। पुनश्च आत्वमिति पदेन टाप् इति ग्राह्यं, टाप् न भवति इति अभिप्रायः। अथवा शेषे लोपः इत्यनेन टी लोपः जायते, अतो टी लोपे सति अतो गुणे पररूपानन्तरमेव प्रवर्तते, तत् पूर्वमतो गुणिति पररूपं पश्चात् टी लोपः, अतः अदन्तत्वाभावात् टापः प्राप्तिरेव न जायते इत्यपि प्रकारान्तरेण समाहितमाचार्येण। अत्र पठितानि यानि सूत्राणि तत्तोपात्राणि प्रातिपदिकानि च साक्षात् तदन्ते कार्याणि लभन्ते, अर्थात् सर्वत्रापि येन विधिस्तदन्तस्य इत्यस्य सूत्रस्य प्रयोजनावसरे स्वयमेव भाष्यकृता निगदितं। प्रयोजनं च सर्वनामाव्ययसंज्ञायाम्, अर्थात् यथा अव्ययसंज्ञा क्रियते अतएव अधिहरि इत्यत्र सुलोपः, अन्यथा केन लोपः स्यात्। तेन प्रयोजनं च सर्वनामाव्ययसंज्ञायां सर्वनामसंज्ञा अपि तदन्तविधेः भवत्येव। अतः यदा एतेषां शब्दानां शब्दान्तरेण सह समासो भवति, तेन अतित्वम् इत्यादीनि रूपाणि परमत्वम् इत्यादीनि रूपाणि भवन्त्येव। एवं युवाम् आवाम् अत्र युवाओ द्विवचने प्रथमायास द्विवचने भाषायाम् इत्यनयोः प्रवृत्तिर्जायते। सूत्रार्थस्तु एवं क्रमेण अवगन्तव्यः। युवाओ द्विवचने इत्यत्र द्विवचने इति विशेषणं युष्मदस्मत् शब्दयोः विमतम्, अतएव दुरुक्तयोः इति वाक्यम् उपात्तम्। मा पर्यन्तस्याधिकारः, तेन अनयोः शब्दयोः मा पर्यन्तस्य क्रमशः युवाओ स्तः विभक्तौ। प्रथमायास द्विवचने भाषायाम् इत्यस्य तु द्विवचने इति पदं विभक्तभिप्रायेण अवगन्तव्यं भवति। तदेव ग्रन्थकृता उल्लिखितम् औङ् इत्येव सुवचम् इत्यर्थः। तेन सूत्रार्थः सम्पद्यते भाषायां द्विवचने परतः युष्मदस्मदोः अकारान्तादेशो भवति। तेन युष्मद् औ अस्मदौ इत्यवस्थायाम् औ इत्यनयोः प्रथमात्वात् अमादेशे आत्वे म पर्यन्तस्य युवाओ विहितौ, तदनु पररूपे रूपद्वयं सम्पन्नतां याति। एवं कृत्वा बहुवचने युयुवयोजसि इति विशेषसूत्रस्य प्रकल्पना जायते। ततः अन्ये च विधयः पूर्वत् एव प्रकल्पनीयाः भवन्ति। अमादेशः गे प्रथमयो इत्यनेनापि। त्वां माम् इत्यत्र त्वमावेकवचने तृतीयायाञ्च इत्यादीनि सूत्राणि सन्ति, अतः तेषामपि प्रक्रिया प्रकल्पनीया भवति। अत्र द्वितीयायां बहुवचने ससो नः इति सूत्रं भवति, तस्यापि प्रकल्पना कृत्वा युष्मान् अस्मान् इत्यादि रूपाणि प्रकल्पयितुं शक्यन्ते। त्वया मया इति यो च सूत्रं प्रवर्तते, त्वमावेकवचने च इत्यस्य व्याख्यानमपि कृतमपि तेन त्वया मया इत्यपि जायते। अत्र युवाभ्याम् आवाभ्यां युष्माभिः स्माभिः अत्र आत्मविधिः सूत्रं युष्मदस्मदोः अनादेशे स्पष्टमेव। एवं चतुर्थैकवचने तुभ्यमहियोगसि इत्यादीनि रूपाणि भवन्ति। अत्र तुभ्यमहियो गञ् इत्यादि रूपमेव प्रमुखरूपेण वर्तते। पुनश्च युष्मभ्यमस्मभ्यम् इत्यत्र भिषो अभ्यम् इत्यादीनि एव सूत्राणि भवन्ति। अत्र अङ्गवृत्तिपरिभाषया बहुवचने झल्लेत् इत्यनेन प्राप्तमेत्वं वारिते। त्वत्मत् इत्यत्र एकवचनस्य च प्रवृत्तिर्भवति। पुनश्च सर्वं समानमेव। युष्मदस्मत् भिषो अदादेशः पंचम्या इति सूत्रेण विधीयते। पुनश्च तौमम् अत्र तौममौ गसि मुख्यं सूत्रमस्ति। गसो अस्यात् युवयोः आवयोः युवाओ द्विवचने ओषि च शेषे लोपः इत्यादीनि प्रमुखानि सूत्राणि प्रवर्तन्ते। युष्माकम् अस्माकम् इत्यत्र तु आत् यत् निमित्तेतर विभक्तौ परतः शेषे लोपः इत्यनेन अन्तलोपे तथा सुटि सुरागम विशिष्टस्य सामाकम् इत्यनेन निर्देशने मेलने युष्माकम् अस्माकम् इत्यादि रूपं भवति। पुनश्च अत्र सामाकं ससुट्क निर्देशः एव अन्तलोपे प्रमाणं भवति, अन्यथा टीलोपे अकारस्य अभावात् सुटागमस्य अभावेन तत्र
सामाकम् इति निर्देशः अनुत्पन्नः स्यात्। अतएव भाष्यकृतः प्रामाण्येन सूत्रगतः प्रामाण्येन च व्याख्यानद्वयं शेषे लोपः इति सूत्रस्य आचार्यैः सम्पादितम्। अत्र एकम् अस्ति प्रमुखं समसमाने द्वैकत्ववाचिनि युष्मदस्मदि समासार्थो अन्यसंख्यश्चेत् ततो युवावौ त्वामपि। अस्याः कारिकायाः अयमभिप्रायः यदि समसमाने युष्मदस्मदि द्वैकत्ववाचिनौ तथापि समासार्थः भिन्नसंख्या विषयः तदापि युवावौ त्वामपि भवतः, अर्थात् त्वां मां वा अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ताः एवं युवाम् आवां वा अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ताः इत्यत्र अत्यादयः क्रान्त्यादर्थे द्वितीयया इति वार्तकेन समासे सत्यपि युष्मदस्मदोः द्वुत्व एकत्व अन्यतर विशिष्ट संख्या वाचिनोः सत्वात् तत् निर्दिष्टाः आदेशाः भवन्त्येव। पुनश्च अत्र प्रकरणस्य एवं संकलनं कर्तव्यं यत्त्वाहौसौ युवयोजसि तुभमह्योगसि तौममोगसि एभिः सूत्रे ये आदेशाः विहिताः तेषामपि विधानम् अनेन उपक्रमेण स्यात्। अतः समस्यां परिगणय्य तृतीयकारिकायां समाधानम् आचष्टे आचार्यः एते परत्वाद् बाधन्ते युवावो विषये सुखे त्वामपि प्रबाधन्ते पूर्वप्रस्यजितः। अर्थात् एते आदेशाः स्वकीये विषये सुजसादौ युवावो बाधन्ते परत्वात्। कथनस्यमभिप्रायः युवावापेक्षया एतेषां परत्वमस्ति, तेन युवावौ इत्यनयोः प्राबल्यं भवति। अथ च युष्मदस्मदि अनेकसंख्ये समासार्थवशात् जायते तदा प्रकृतिगत द्वैकार्थत्वाभावात् युवावौ त्वमौ इत्यनयोः विधानं न भवति। इदमेव एषा कारिका स्पष्टं करोति। द्वैकसंख्या समासार्थो बहुवर्थी युष्मदस्मदि तयोरेकतार्थत्वात् न युवावौ त्वामपि। एवं प्रकारेण बहुधा युष्मदस्मद् विषये प्रक्रियाविशेषाः परिचर्चिताः। अत्र कश्चित् सामान्यतः केचन अंशाः अवश्यमेव निरूपणीयाः भवन्ति। तत्र सूत्रं भवति युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वानावौ इति। अस्मिन् सूत्रे पदस्य पदात् अनुदात्तं सर्वमपदादौ इति सूत्रत्वमधिकैते। तेन सूत्रार्थो भवति पदात् परयोः अपदादौ स्थितयोः षष्ठी चतुर्थी द्वितीयास्थयोः वानौ एते आदेशौ स्तः। तौ च अनुदात्तो भवतः बहुवचनस्य वचनसौ इत्यस्य अर्थस्तु बहुवचनस्य विषये वचनसौ भवतः इमौ आदेशौ च वाम्नौ अप इत्यनयोः आदेशयोः अपवादभूतौ। उत्सर्गापवाद समान विषयतया येषाम् अपि समान विषयितयो परिकल्पनीया भवति। एकवचने ते मयावेकवचनस्य इत्यनेन ते मे इत्येतौ आदेशौ भवतः। अत्रापि षष्ठी चतुर्थैकवचने एतेषां विधानं सिद्धं भवति। द्वितीयवचने तु त्वामौ द्वितीयायाः इति सूत्रं प्रवर्तते। तेन त्वामौ इत्येतौ आदेशौ भवतः। एतेषां प्रयोगविधीनां संकलय्य एकम् अनुपमं पद्यम् उदाहरति आचार्यः श्रीदीक्षितः। शीशस्त्वावतु मापीहि दत्तात् ते मेपि शर्मसः स्वामी ते मेपि स हरिः पातु वामपि नो विभुः सुखं वाम नौ ददाति सः पतिर्वामपि नौ हरिः सोऽव्याद् वो नः शिवं वो नो दद्यात् सेव्योत वः स नः। अत्र त्वा अवतु इत्यत्र त्वामिति मापिहि इत्यत्र मामिति ते मे इत्यत्र तुभ्यं मह्यं स्वामी ते मे इत्यत्र तौ मम वाम नौ इत्यत्र युवाम आवाम सुखम वाम नौ इत्यत्र युवाभ्याम आवाभ्याम पतिर्वामपि नौ इत्यत्र हरिः युवयोः आवयोः सोऽव्यात् नः इत्यत्र युष्मानस्मान् इति शिवं वो न इत्यत्र युष्माभ्यम् अस्मभ्यं वः सः न इत्यत्र युष्माकम् अस्माकम् इत्यादीनि समानरूपाणि गेयानि। पुनश्चावधेयम् एतेते युष्मदस्मदादेशाः समानवाक्ये भवन्ति। उक्तन्तसूत्रेण समानवाक्ये निघातुष्मदस्मदादेशाः वक्तव्याः। एकवाक्यमित्यस्य अखण्डवाक्यमित्यर्थः। उक्तञ्च एकतिङ्वाक्यम् अर्थात् एक तिङर्थमुख्यविशेषकं वाक्यम् इत्येव परिकल्पनीयं भवति। अतएव उदनं पज तौ भविष्यति इत्यत्र आदेशाः न भवन्ति।
अखण्डवाक्यस्य अभावात् अन्यथा अत्रापि ते मे इत्यपि आदेशः स्याताम्। शालीनां तेउदनं दास्यामि इत्येतस्याः क्रियायाः सत्वात् अन्येषां पदानां तत्रैव अन्वयात् युष्मदस्मदादेशाः भवन्त्येव। किञ्च अन्वादेशविषये एते विकल्पेनापि भवन्ति। अन्वादेशे तु नित्यमेव विधानम् एतेषां। पुनश्च अव्ययमिति समुच्चयं बोधयति। वा इति विकल्पे हा इत्यद्भुते अह इति खेदे एव अवधारणे एतेषां योगे युष्मदस्मदादेशाः न भवन्ति। परस्परा सम्बद्धे तु भवन्त्येव, यथा हरो हरिश्च मे स्वामी तथा च सूत्रं न च वा हा है यो युक्ते इति। ज्ञानार्थक धातुरेपि ते आदेशाः न भवन्ति। स च ज्ञानार्थको धातुः अचाक्षुषे विषये स्यात् इत्यपि अपेक्षितं वर्तते। सूत्रं पश्चार्थैश्चानालोचने इति उदाहरणानि चितसा त्वां समीक्षते इत्यादीनि। आलोचने तु भवन्त्येव एते आदेशाः भक्तस्त्वा पश्यति चक्षुषा इत्यादीनि। एवं प्रकारेण बहुविधानि रूपाणि अन्वादेश विषये परिकल्पितानि आचार्येण। अतः एवं वक्तुं शक्यते यत् अन्वादेश विषयता अस्ति तत् एतेषाम् आदेशानां नित्योपक्रमः, अन्वादेश विषये एतेषाम् आदेशानां प्रकारान्तरेण उपक्रमः, विकल्पेन उपक्रमः अवगन्तव्यः। अस्य पाठस्य एवं सारांशः भवति यत् एतेषां शब्दानां निपातनं जायते। तेषु शब्देषु केचन विशिष्टाः विधयाः, यथा जकारस्य स्थाने कुत्वं कृतं, नकारस्य स्थाने कुत्वं कृतं, क्वचित् सम्प्रसारणमपि न प्राप्तं, तत्र सम्प्रसारणमपि विहितं, समेषां विधीनां परिकल्पना निपातनसामर्थ्यात् करणीया भवति। तत्र युष्मदस्मत् शब्दयोः यावन्तोऽपि प्रकाराः विशेषतः निरूपिताः तत् अन्वादेशविषयाः को भवन्ति समानविषयाः, एकतिङ्वाक्यम् इत्यादीनि अनेकानि नवीनानि मतानि उपस्थापितानि। तेषामपि परिकल्पना स्वयमेव आचार्यानुरोधेन करणीया भवति। पुनश्च तत्र समसमाने युष्मदस्मदि इत्यपि काचित् चर्चा जायते। क्वचित् एकवचनं द्विवचनं प्रकृत्यर्थे उपस्थापितं, क्वचित् विभक्त्या सह समन्वयः स्थापितः। एवं यथा यथं ग्रन्थमाधारीकृत्य व्याख्यानमत्र उपस्थापितं। मन्येऽहम् अनेन व्याख्यानेन समेषां यथा सामर्थ्यं बोधस्तु स्यादेव इत्येव कृत्वा अत्र अहं विरमामि।